नमो नमः सुप्रभातम् अहम् पदं हि सर्वत्र गुणैर्निधीयते इति शीर्षकोपरि किञ्चित् वक्तुं कामः यतो हि अस्माकं परिचर्चा आलोचना गुणानां उपरि भवति तत्र अहं समुचितं मन्ये विषयोपरि किमपि वक्तुं पदं हि सर्वत्र गुणैः निधीयते अस्मिन् संसारे ये पदं प्राप्नुवन्ति ये पदं प्राप्ताः ये पदं प्राप्स्यन्ति ये पदं प्राप्नुवन्ति अधुना प्रतिदिनम् अपि जनाः पदं प्राप्नुवन्ति ते अवश्यं स्वकीयैः गुणैः एव प्राप्नुवन्ति अर्थात् पदप्राप्त्यर्थं गुणाः एव कारणानि यदि गुणाः न भविष्यन्ति तर्हि पदानां सुप्राप्तिर्न भविष्यति अतः पदप्राप्त्यर्थं गुणाः एव कारणस्वरूपाः पदं हि सर्वत्र गुणैः गुणै नाम सुगुणैः शोभनीयैः गुणैः एव प्राप्यते अत्र वयं सर्वे पश्यामः विभिन्नाः विषयाः सन्ति सहस्रं छात्राः लक्षशः छात्रां विभिन्नं विषयम् उररीकृत्य अवलम्ब्य पठन्ते पठनान्ते एव ते विभिन्नेषु अराजकीय कम्पानि इत्यत्र विभागेषु प्रतिदिनं पदं प्राप्नुवन्ति यथा ते विभिन्न विभागे एव पठन्ति पठनान्ते ते अपि विभिन्नेषु विभागेषु विभिन्नेषु देशेषु अपि वृत्तिं लभन्ते भारते लभन्ते अनेके भारतमतिरिच्य विदेशे गत्वा अपि बहु धनानि अर्जयन्ति अत्र गुणाः एव कारणस्वरूपाः गुणिनाम् आदरः न तु देशे भवति परन्तु विदेशे अपि भवति अतः पदं प्राप्त्यर्थम् आत्मनः सुगुणाः आत्मनः योग्यता एव कारणभूता आत्मनः योग्यतायाः वर्धनाय प्रचेष्टा करणीया प्रचेष्टा नाम छात्राणाम् अध्ययनं तपः तपः एव आचरणीयं कर्म एव करणीयं निरन्तराभ्यासः एव करणीयं ध्यानेन पाठाः पठितव्याः वाग्मिता भवेत् किमर्थं वाग्मितं विना कथनशक्तिं विना ये विदेशे गच्छन्ति ते चेत् वक्तुं न शक्नुवन्ति आङ्ग्लभाषया तदा तेषां सम्पर्कः चेत् तेषां सम्पर्कः भाषासम्पर्कः न भवेत् चेत् तर्हि वृत्तिः सम्यक्तया न एव चलिष्यति
नैव निर्भायिता भविष्यति। सम्यक्तया वृत्तिं कर्तुं एव वृत्तेः निर्वहणार्थं कथनशक्तेः भाषणशक्तेः अतीव आवश्यकता वर्तते। अतः तत्रैव आगच्छति आङ्ग्लभाषायाः शिक्षा, कम्पानी सर्विस् इत्यत्र राजकीयवृत्तौ आङ्ग्लभाषायाः आधिक्यम् अनुभूयते। अतः आङ्ग्लभाषामाध्यमेन, यतोहि आङ्ग्लभाषामाध्यमेन तेषां वाणिज्यादिकं, तेषां व्यवहारः, वृत्तिव्यवहारः एव आङ्ग्लभाषामाध्यमेन भवति। अतः सर्वे एव गुणानां विकसनं कर्तव्यं। गुणानां विकसनेन एव व्यक्तेः, परिवारस्य, समाजस्य कल्याणं भवति इति भावः। नमो नमः। सत्यमेव पदं एव गुणैर्निधीयते।